पञ्चतन्त्रं कथाः कथं कथयतु कथां कथयतु मातामही कथां कथयतु। कथायाः नाम काकस्य उपायः। कश्चन महावृक्षः आसीत्। तत्र कश्चन काकः पत्न्या सह वसति स्म। तस्य एव वृक्षस्य कोडरे कश्चन कृष्णसर्पः अपि वसति स्म। यदा काकी प्रसूता भवति तदा कृष्णसर्पः तस्याः शावकान् खादति स्म। एतेन काकः काकी च महद्दुःखम् अनुभवतः स्म। अतः एकदा काकः स्वमित्रस्य शृङ्गालस्य समीपं गत्वा उक्तवान्, भो मित्रा, सः कृष्णसर्पः कथञ्चित् मारणीयः। भवान् कमपि उपायं सूचयतु इति। शृङ्गालः एकम् उपायं सूचितवान्। तद् श्रुत्वा काकः बहु सन्तुष्टः। तदनन्तरं काकः उड्डयनं कुर्वन् नगरम् आगतवान्। तत्र महाराजस्य प्रासादस्य सरोवरे अन्तःपुरस्त्रियः जलक्रीडायां मग्नाः आसन्। तासां वस्त्राणि आभरणानि च सरोवरस्य सोपानेषु स्थापितानि आसन्। काकः तत्र गतवान्। एकं सुवर्णहारं स्वीकृत्य आरण्याभिमुखं प्रस्थितवान्। तद् दृष्ट्वा राजभटाः काकम् अनुसृतवन्तः। काकः अरण्यम् आगत्य महावृक्षस्य कोडरे तं हारं पातितवान्। स्वयं दूरं गतवान् च। राजभटाः तत्र आगतवन्तः। कोडरे ते हारं दृष्टवन्तः। तदा तत्र स्थितः कृष्णसर्पः कोपेन बहिः आगतवान्। राजभटाः दण्डप्रहारेण तं मारितवन्तः। हारं च नीतवन्तः। तदनन्तरं काकः पत्न्या सह सुखेन जीवितवान्। धन्यवादः।